In this lesson, we will be studying the Tavya Pratyaya in all the lingas and all the rupas. We just saw one form of Tavya Pratyaya. Now we will see the forms in all vibhaktis and all lingas. Forms of Tavya Pratyaya in all lingas and usage. Kalyani Mahesh. Patitavyaha, patitavya, patitavyam. Gantavyaha, gantavya, gantavyam. क्रेतव्यः क्रेतव्या क्रेतव्यम् स्मर्तव्यः स्मर्तव्या स्मर्तव्यम् तमाम धन्यवादः महोदय धन्यवादः राधिका राघवन् नमस्ते महोदय ग्रन्थः पठितव्यः गीता पठितव्या पुराणं पठितव्यम् ग्रामः गन्तव्यः पाठशाला गन्तव्या गृहं गन्तव्यम् स्यूतः क्रेतव्यः लेखनी क्रेतव्या पुस्तकं क्रेतव्यम् अनुभवः स्मर्तव्यः वार्ता स्मर्तव्या मित्रं स्मर्तव्यम् सो इन ऑल दीस केसेस द तव्य प्रत्यय इज फॉलोइंग द लिंग ऑफ द कर्मपद सो ग्रंथः इज पुल्लिंग देयरफॉर पठितव्यः इज पुल्लिंग गीता is thrilinga therefore patitavya puranam is napumsaka linga therefore patitavyam similarly for the other dhatus shrikant arya now can you use tavya pratyaya and make sentences with the first verb drashtavyah drashtavya ayodhya drashtavya kashi drashtavya pyagah drashtavyah पाटलिपुत्रं द्रष्टव्यं विजयनगरं द्रष्टव्यं सोमनाथः द्रष्टव्यः श्रीनिवासनय्यर् पिता नन्तव्यः माता नन्तव्या उत्तमं भगवान् नन्तव्यं भगवान् इस् पुल्लिङ्गा देयरफॉर भगवान् नन्तव्यः गुरुः नन्तव्यः धर्मः नन्तव्यः सत्यं नन्तव्यं वेदः नन्तव्यः नदी नन्तव्या एक्सलेंट उत्तमं धन्यवादः धन्यवाद सर्वरोहिता प्राणः रक्षितव्यः कीर्तिः रक्षितव्या उत्तमं पुत्रः रक्षितव्यः पुत्री रक्षितव्या मित्रं रक्षितव्यं भार्या रक्षितव्या वित्तं रक्षितव्यं बंधुः रक्षितव्यः एक्सलेंट धन्यवादः सौम्या मधुसूदन चोरयितव्य आभरणं चोरयितव्यं अश्वः चोरयितव्यः विग्रहः चोरयितव्यः दूरवाणी चोरयितव्यम् दूरवाणी स्त्रीलिङ्गा दूरवाणी चोरयितव्या यानं चोरयितव्यम् पादरक्षा चोरयितव्या उत्तमम् एक्सलेंट सो वी शुड आस्क न चोरयितव्य एक्चुअली दिस एक्सरसाइज शुड नॉट हैव बीन चोरयितव्यः आई शुड हैव एडेड वन न कारादे सुशीला सुब्रमण्यन धर्तव्य वस्त्रं धर्तव्यम् ऊरुकं धर्तव्यम् कटिपट्टः धर्तव्यः युतकं धर्तव्यम् निचोलः धर्तव्यः शाटिका धर्तव्या कङ्कणं धर्तव्यम् उत्तमम् कैन यू टेल द मीनिंग्स ऑफ ऑल दीस वर्ड्स वस्त्रम इज क्लॉथ वस्त्रं धारण करना ऊरुकं व्हाट इज द मीनिंग ऑफ ऊरुकं ऊरुकं आई थिंक इज इट ब्लाउज नो पैंट पैंट हां यस हाफ पैंट इज इट हाफ पैंट नो फुल पैंट आई थिंक फुल पैंट अर्धोरुकं इज फुल हाफ पैंट अर्धोरुकं ओके पैंट एंड कटिपट्टह आई एम नॉट आई थिंक इज इट बेल्ट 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 Yutakam is shirt, I think. Shirt. Nicholaha probably is blouse. Frock, I think. Frock. Shatika, is it sari? Sari. Kankanam is bangle. Should wear vastram, like that it will come. Like that. Vivek Bhatta. Viveka.
Devam namami. Devaha nantavyaha. So we should not use devam nantavyam. Katham likhasi katha lekhitavya. What we should not use? Katham lekhitavyam we should not use. Paropakaram karoti paropakaraha kartavyaha. Paropakaram kartavyam. Most often made mistake. Paropakaram kartavyam. Paropakaram kartavyam. They will think that kartavyam is therefore paropakaram also should be or something. So it should be paropakaraha kartavyaha katha lekaniya devaha nantavyaha. This is what is the correct usage. Dhanyavada Viveka. Dhanyavada. Gitayan, this is satyam vada. Now we should use tavya pratyaya for this. Satyam vaktavyam. Tom. Dharmam chara. Dharmam charitavyam. Charitavyam. Okay, you will see that. Svadhyayam anuvartaya. Svadhyayam anuvartavyam. Oh, anuvartitavyam. Anuvartitavyam. Okay. Now here, see one thing you should, the previous dharmam example, chara. I just want to highlight the previous example. Now you see, this is what I am trying to highlight. Yeah, yeah, yeah. Dharmam chara. Devaha nantavyaha. Now yeah. Dharmaha charitavyam. Charitavyaha. Dharmaha charitavyaha. Svadhyayaha anuvartavyam. Mataram mataraha. Now mataram should be converted to mata. Mata pujayitavyam. Atitihi satkurutavya. Satkartavyam. Satkartavyam. So atitihi is pulling a satkartavyaha. Atitihi satkartavyaha. Durasham tyaja. Durasha. Durasham tyajatavyam. Tyaktavyam. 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 I'm sorry. But durasha is what? Durasha. Trilinga. Durasha akaranta. Okay. Durasha. Tyaktavya. So satyam varitavyam, dharmaha charitavyaha, svadhyayaha anuvartayitavyaha, mata pujayitavyaha, atitihi satkartavyaha, durasha tyaktavya. Can you read this full slide once? Sure. Satyam vada, satyam vaditavyam, dharmam chara, dharmaha charitavyaha, svadhyayam anuvartaya, Svadhyayaha anuvartayitavyaha. Mataram pujaya, mata pujayitavya. Atitim satkuru, atitihi satkartavyaha. Durasham tyaja, durasha tyaktavya. Dhanyavada. Dhanyavada. GGSS Prashant Kumar. Heading patitva, shirshakam patitva patatu. Tavya pratyajantaha vachanatraye rupani. Pullingam patitavyaha patitavyau patitavyaha strilingam patitavya patitavye patitavyaha napumsakalingam patitavyam patitavye patitavyani. Can you read this shabda now? Karantaha pullingaha patitavya shabdaha patitavyaha patitavyau patitavyaha he patitavya he patitavyau he patitavyaha Patitavyam, patitavyo, patitavyan, patitavyena, patitavyapyam, patitavyehi, patitavyaya, patitavyapyam, patitavyepyaha, patitavyata, patitavyapyam, patitavyepyaha, patitavyasya, patitavyayoho, patitavyanam, patitavye, patitavyayoho, patitavyeshu. Dhanyavada. Dhanyavada. Kirtana. Akaranta strilingaha, patitavya shabdaha. आकारांतः स्त्रीलिंगः पठितव्या शब्दः पठितव्या पठितव्ये पठितव्याः हे पठितव्ये हे पठितव्ये हे पठितव्याः पठितव्यं पठितव्ये पठितव्यां पठितव्यां पठितव्ये पठितव्याः पठितव्या पठितव्यया पठितव्यया पठितव्याभ्यां पठितव्याभिः पठितव्यायै पठितव्याभ्याम पठितव्याभ्यः पठितव्यायाः पठितव्याभ्याम पठितव्याभ्यः पठितव्यायाः पठितव्ययोः पठितव्यानां पठितव्याम पठितव्यायाम पठितव्यायाम पठितव्ययोः पठितव्यासु. उत्तमं, धन्यवादः. विजयलक्ष्मी भगिनी. अकारान्तः नपुंसकलिङ्गः पठितव्यशब्दः पठितव्यं पठितव्ये पठितव्यानि हे पठितव्य हे पठितव्ये
पठे पठितव्यानि पठितव्यं पठितव्ये पठितव्यानि पठितव्येन पठितव्याभ्यां पठितव्यैः पठितव्याय पठितव्याभ्यां पठितव्याभ्यां पठितव्येभ्यः पठितव्यात् पठितव्याभ्यां पठितव्येभ्यः पठितव्यस्य पठितव्ययोः पठितव्यानां पठितव्ये पठितव्ययोः पठितव्येषु धन्यवादः महोदय सीताराम सुब्रह्मण्यम सो सपोज देर इज नो कर्मपद देन नपुंसकलिंग एकवचन हैज टू बी यूज्ड दैट इज व्हाट वी शुड रिमेंबर प्रातःकाले स्नाति प्रातःकाले स्नातव्यं वेगेन धावति वेगेन धावितव्यं सम्यक् पठति सम्यक् पठितव्यं कुत्र गच्छसि कुत्र गन्तव्यं सर्वदा स्मर सर्वदा स्मर्तव्यं धन्यवादः धन्यवादः श्रीकान्तार्य अहं वदामि वा हा वदतु प्रज्ञा भगिनी उत्तरैः न पठितव्यानि नो सी इफ देयर इज नो कर्मपद वी जस्ट हैव टू यूज नपुंसकलिंग उच्चैः न हसितव्यं न भाषन्ते न भाषितव्यं श्रद्धया पठन्ति श्रद्धया पठितव्यं सत्तात्रेभ्यः यच्छन्ति सत्तात्रेभ्यः दातव्यं दातव्यं कदा आगच्छामि कदा आगन्तव्यम् उत्तमम् किमर्थं स्वरसे किमर्थं स्वरितव्यम् उत्तमं धन्यवादाः धन्यवादाः रविकिरण् महोदय आरोढव्यः अश्वः आर् शुड् बि रोड् आरोढव्यम् अश्वम् आनय ब्रिङ्ग् द हार्स् विच् इस् सूटबल् फार् रैडिङ्ग् आरोढव्येन अश्वेन अश्वेन सह आगच्छ गो वित् द हार्स् विच् इस् सूटबल् टु रैड् आरोढव्याय अश्वाय जलं देहि गिव् वाटर् टु द हार्स् सूटबल् फार् रैड् आरोढव्यात् अश्वात् भयं किमर्थं वै डु यु फियर् फ्रम् द हार्स् सूटबल् टु रैड् आरोढव्यस्य अश्वस्य नाम किं वाट्स् द नेम् आफ् द हार्स् विच् इस् सूटबल् टु रैड् आरोढव्ये अश्वे प्रीतिः भवतु लेट् देर् बि अफेक्षन् इन् द हार्स् विच् इस् सूटबल् टु रैड् सो वि अण्डर्स्टुड् नौ आरोढव्यम् अश्वम् आरोढव्येन अश्वेन दव्याय दिस् इस् अ प्रयोग आफ् तव्य प्रत्यय इन् डिफ्रेण्ट् विभक्तिस् वाट् आर् द थिङ्ग्स् दट् वि नीड् टु रिमेम्बर् रिगार्डिङ्ग् तव्य प्रत्यय लिङ्गत्रये अपि रूपाणि सम्भवन्ति कर्मपदस्य लिङ्गं वचनं च अनुसरति सामान्यप्रयोगः यथा तत्र विध्यर्थे प्रयोगः अस्ति अन्यच्च कर्मपदस्य विशेषणत्वेन अन्यासु विभक्तिषु प्रयोगः नौ एनिबडि हु केन् रीड् दि श्लोक प्रगुण् प्रियवाक्यप्रदानेन सर्वे दुष्यन्ति जन्तवः तस्मात् तदेव वक्तव्यं वचने का दरिद्रता सो विच् इस् द तव्य प्रत्यान्तरूप हियर् वक्तव्यं सर् सो तस्मात् तदेव वक्तव्यं प्रियवाक्यमेव वक्तव्यं प्रियवाक्यप्रदानेन सर्वे जन्तवः तुष्यन्ति आल् दि लिविङ्ग् बीङ्ग्स् आर् हेपी वेन् दे लिसन् टु स्वीट् वर्ड्स् तस्मात् तदेव वक्तव्यं देर्फोर् वि शुड् टाक् स्वीट्लि वि शुड् टाक् गुड् वर्ड्स् अण्ड् स्वीट् वर्ड्स् वचने का दरिद्रता वै पावर्टि इन् वर्ड्स् नौ दिस् इस् वन् श्लोक Then in Bhagavad Gita, we have few shlokas. Ragun, can you read this also? Yes, sir. Dātavyam iti yad dānam dīyate nupakārine Deshe kāle cha Deshe kāle cha pātre cha tad dānam sātvikam smṛtam Dātavyam Dātavyam iti yad dānam That which is worthy of giving That dāna which is worthy of giving It should be given at an appropriate desha kāla and pātra If it is given at an appropriate desha, kala and patra, it is called a sattvika dana. Desha means in the right location, kala means at the right time, patra means to the right deserving person. Dhanyavadaha. I think with this we finish the tavya pratyaya. And we finish the Kridanta chapter actually. The topic, main topic of Kridanta.